नमस्ते प्रियप्रेक्षकाः। अथ श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः द्वितीयः श्लोकः अहमत्र पठामि। सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। अथ श्लोकस्य पदच्छेदः। सन्न्यासः कर्मयोगः च निःश्रेयसकरौ उभौ तयोः तु कर्मसन्न्यासात् कर्मयोगः विशिष्यते। अनन्तरं श्लोकस्य अन्वयः। सन्न्यासः कर्मयोगः च उभौ निःश्रेयसकरौ भवतः तयोः तु कर्मयोगः कर्मसन्न्यासयोगात् विशिष्यते। अन्ते श्लोकस्य सारांशश्च। कर्मसन्न्यासः कर्मयोगः च द्वावपि मोक्षप्रदौ भवतः। तथापि अनयोः कर्मसन्न्यासात् कर्मयोगानुष्ठानमेव वरं विशिष्टं च भवति इति भगवान् कृष्णः अर्जुनं प्रति उपदिशति। धन्यवादः।